नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 33तमः श्लोकः अहमत्र पठामि। सदृशं चेष्टते स्वस्याः प्रकृतिज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति। अतः श्लोकस्य पदच्छेदः सदृशं चेष्टते स्वस्याः प्रकृतेः ज्ञानवान् अपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। अतः श्लोकस्य अस्य अन्वयः ज्ञानवान् अपि स्वस्याः प्रकृतेः सदृशं चेष्टते भूतानि प्रकृतिं यान्ति निग्रहः किं करिष्यति। अन्ते श्लोकस्य सारांशश्च ज्ञानसम्पन्नः नरः अपि स्वस्य वासनाम् अनुसृत्य प्रवर्तते। सकलाः प्राणिनः स्वस्य वासनाम् अनुसरन्ति। स्वस्य वासनां नाशयितुम् उपायानि अननुष्ठीय बलात्कारेण निग्रहणात् प्रयोजनं किं भविष्यति इति कृष्णः अर्जुनं प्रति पृच्छति। धन्यवादः।